ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। पंचम मंत्रतः एकवारं स्मरामः। अविद्यायामन्तरे वर्तमानाः अविद्यायामन्तरे वर्तमानाः स्वयं धीराः पण्डितं मन्यमानाः स्वयं धीराः पण्डितं मन्यमानाः तन्द्रम्यमाणाः पर्यन्ति मूढाः अन्धेनैव नीयमाना यथान्धाः न साम्परायः प्रतिभाति बालम् प्रतिपालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानी पुनः पुनर्वशमापद्यते मे। श्रवणायापि बहुभिरयो न लभ्यः शृण्वन्तोऽपि बहवोऽयं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः एवं ब्रह्म विद्यायाः सूक्ष्मता यतः ब्रह्म स्वयं सुसूक्ष्मं
अतः सुसूक्ष्मं यद् ब्रह्म तत् ज्ञातुम् अन्ये स्थूलाः उपायाः न सम्भवन्ति। अतः येन माध्यमेन ब्रह्म ज्ञापनीयमस्ति सा या विद्या सा अपि प्रत्यक्षतया इदमित्थमिति वक्तुं न शक्यते। तस्मात् उपायेन वक्तव्यं भवति। अतः सा विद्या अपि उपायेन एव निर्देष्टुं शक्नोति। एतस्मात् कारणात् सुष्ठु वेद्यं नास्ति, सहजतया वेद्यं नास्ति। सहजतया वेद्यं नास्ति, तस्मात् सहजतया अवगन्तारः अपि न सन्ति। अतः अवगन्तॄणां संख्या न्यूना अस्ति। ब्रह्म विद्यां ये जानन्ति आत्मसाक्षात्कृताः तेषु एकं तु परोक्ष ज्ञानं पर्याप्तं नास्ति। परोक्ष ज्ञानं भवितुम् अर्हति, परन्तु यदि अपरोक्ष ज्ञानं नास्ति तर्हि सः अन्यान् बोधयितुम् असमर्थः, यतः स्वयमपि स्पष्टतया न जानाति। अतः एवं चेत इतोपि दुर्लभता एव अत्र सूचयति। एकं तु यदि कश्चन संसारात् विमुक्तिम् इच्छति, कुतः कस्मात् कुत्र गत्वा सः तत् ज्ञानं प्राप्नुयात्, तादृशः कश्चन आचार्यः अपेक्षते। आचार्यः अपि कुतश्चित् प्राप्य एव तादृशः भवितुम् अर्हति। दुर्लभाः तादृशाः ये एतां विद्यां ब्रह्म विद्यां दातुं शक्नुवन्ति, ये आत्मसाक्षात्कृताः सन्ति। अतः अहं श्रोतुम् इच्छामि, परन्तु कश्चन श्रावयति, सः एव न दृश्यते न लभ्यते चेत् अहं कथं श्रोतुं शक्नोमि। अतः श्रवणाय अपि बहुभिः यो न लभ्यः इति एकम्। द्वितीयं, कदाचित् कश्चन तादृशः कुत्रचित् अस्ति, सः श्रावयति, आत्मविद्यां वदति, ददाति, परन्तु तां विद्यां श्रोतुं जनाः न इच्छन्ति। आरंभे एव उक्तं यमराजेन श्रेयश्च प्रेयश्च उभे, अर्थात द्वौ अपि श्रेयः प्रेयः एतद्द्वयमपि सर्वेषां मनुष्याणां पुरतः आगच्छतः। परं सर्वेपि जनाः प्रेयः यदस्ति प्रेयसं प्राप्तुमेव प्रयत्नरताः भवन्ति। श्रेयसः पृष्ठतः जनाः न गच्छन्ति। एवं चेत् संसारे निमग्नाः प्रेयसः प्राप्ति एव प्रयत्नरताः, ते श्रेयसः निमित्तं किमर्थं प्रयत्नं कुर्युः, न गच्छन्ति। अतः कश्चन तादृशः आत्मसाक्षात्कारी विद्वान् श्रावयति चेदपि श्रोतुं जनाः न भवन्ति। अतः श्रवणाय बहुभिर्न लभ्यः इति तस्य तात्पर्यम् अभवत्। कदाचित् केचन आगताः शृण्वन्ति, ये शृण्वन्ति शृण्वन्तः अपि बहवः एतम् आत्मानं न विद्युः नावगच्छेयुः, अर्थात श्रुत्वापि सहजतया अवगन्तुं न शक्नुवन्ति। एवं पश्यामः चेत् कश्चन यथार्थं वक्तुं शक्नोति आत्मसाक्षात्कृत विद्वान्, पुनः कश्चन तथैव तस्य समीपं यथा सः बोधयति तद् अवगन्तुं शक्नोति तादृशः कश्चन अपि विद्वान् शिष्यः यः अनुशासितः अस्ति, एतत् सर्वमपि सुदुर्लभम् अस्ति। अतः कश्चन तादृशः उपदेष्टा लब्धः, केचन तथा श्रुत्वा उपदेशं प्राप्य आत्मसाक्षात्कृताः जाताः चेत् एतद् महदाश्चर्यमेव। अर्थात् अहो धन्यम् अहो धन्याः ते इति एवम् उक्तम्।
एवं चेत अस्माकं मनसि प्रश्नः भवति, एते ये उपदेष्टारः सन्ति ते कीदृशाः स्युः? अर्थात ब्रह्म विद्यायाः उपदेष्टा कः भवेत्? समाजे यदि सर्वम् एवं एतत् कश्चन लब्धः चेत् महदाश्चर्यमिति प्राप्तुं न शक्यते। एवं यः एषः ब्रह्मविद्यायाः उपदेशः अस्ति, सः उपदेशः कः उपदेशः अस्ति? कीदृशः जनः उपदेशं कर्तुं शक्नोति इति एतद्विषये उपनिषद् माता श्रुतिः यममुखेन बोधयति। अर्थात एतत् सर्वम् आश्चर्यमस्ति इति श्रुत्वा अस्माकं मनसि निराशता न उत्पद्येत, नैराश्यं न उत्पद्येत, अस्माभिः लब्धुं शक्यते, प्राप्तुं शक्यते इति माता अस्मान् बोधयन्ती अस्ति अग्रिममन्त्रद्वारा। उच्चारयामः। न नरेणावरेण प्रोक्तः नरेणापरेण प्रोक्तः एष सुविज्ञेयो बहुधा चिन्त्यमानः ईश यशस्यो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्ति अनन्यप्रोक्ते गतिरत्र नास्ति अणीयान् ह्यतर्क्यमणुप्रमाणात् अणीयान् प्रमाणात् नरेणावरेण प्रोक्तः एष सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्ति अणीयान् मणुप्रमाणात् न नरेण अवरेण प्रोक्तः एषः सुविज्ञेयः बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिः अत्र नास्ति अणीयान् हि अतर्क्यम् अणुप्रमाणात् इति पदच्छेदः। अन्वयं पश्यामः। अवरेण नरेण, अवरेण नरेण प्रोक्तः एषः बहुधा चिन्त्यमानः न सुविज्ञेयः इति एकं वाक्यम्। अनन्य प्रोक्ते अत्र गतिः नास्ति इति द्वितीयं वाक्यम्। अणीयान् हि अणुप्रमाणात् अतर्क्यम् इन्टू ब्रैकेट अस्ति इति अन्यद् वाक्यम्। एवम् अन्वयक्रमः भवति। एकवारं प्रतिपदं सामान्यमर्थं पश्यामः। अवरेण नरेण विशेषण विशेष्यमस्ति। अत्र अवरेण इति विशेषणं, नरेण नरस्य इति विशेषणमस्ति। अर्थात् नरः अवरः। अत्र द्विधा अर्थं चिन्तयितुं शक्नुमः। एकं तु देवादीनामपेक्षया देवादयः ते श्रेष्ठाः योनिदृष्ट्या, तेषां श्रेष्ठा योनिः। मनुष्यः तेषाम् अपेक्षया अवरः, अर्थात् ते उत्कृष्टाः, एते अनुत्कृष्टाः, निम्नाः इति एकः अर्थः। अवरेण नरेण प्रोक्तः
अर्थात कश्चन तादृशः मनुष्यः यः उत्कृष्टः नास्ति ज्ञानदृष्ट्या प्रागल्भ्यदृष्ट्या तेजदृष्ट्या उत्कृष्टः नास्ति सः यदि एतम् आत्मतत्त्वं वदति तर्हि मनुष्यः इति कारणात् स्वयं देवः नास्ति इति कारणात् स्वात्मानं सम्यक् न जानाति इति कारणात् सः सम्यक् वक्तुं न शक्नोति इति तात्पर्यम् एके इति एकः अर्थः अपरः अर्थः अस्ति अवरेण मनुष्येण नरेण अवरः इत्युक्ते तादृशः मनुष्यः यः आचरणदृष्ट्या व्यवहारदृष्ट्या शास्त्रज्ञानदृष्ट्या ये एतेषु विषयेषु तज्ञाः सन्ति ज्ञातारः सन्ति ते सामान्य मनुष्याणाम् अपेक्षया श्रेष्ठाः भवन्ति अर्थात यस्य अंतःकरणं शुद्धं शास्त्रज्ञाता अस्ति वेदान् अधीतवान् अस्ति जीवने तदाचरणं करोति कृतवान् अस्ति तादृशं तस्य विवेचनमस्ति विवेकः अस्ति शास्त्रं श्रुतवान् श्रुत्वा आत्मा परमात्मा जगत इत्यादि सर्वान् विषयान् जानाति स्वात्मानं च अनुभवति सः श्रेष्ठः अर्थात ज्ञानदृष्ट्या व्यवहारे अपि वयं द्रष्टुं शक्नुमः व्यवहारे सामान्यतया ये जनाः ज्ञानदृष्ट्या शिक्षणदृष्ट्या बहु अल्पं शिक्षणं प्राप्तवन्तः तेषाम् अल्पं ज्ञानम् इति कारणात् तेषाम् अपेक्षया ये अधिकं पठितवन्तः अधिकं शिक्षणं प्राप्तवन्तः तेषाम् अधिकं ज्ञानम् इति विचिन्त्य समाजे आदरः द्वयोः मध्ये आदरभेदः अपि अस्ति एवम् एकः उत्तमः एकः अनुत्तमः एकः ज्येष्ठः एकः कनिष्ठः इत्यादि रीत्या अस्माकं पुरतः अपि एतादृश व्यवहारं दृष्ट्वा उदाहरणमस्ति एवं यः आत्मज्ञानी अस्ति ब्रह्म साक्षात्कार आत्म साक्षात्कार कृत व्यक्तिः अस्ति या सा व्यक्तिः सः जनः अन्येषाम् अपेक्षया श्रेष्ठः भवति एवं अवरेण नरेण इत्युक्ते अश्रेष्ठेन नरेण अज्ञानिना इत्यर्थः कश्चन अज्ञानी यदि आत्मज्ञान विषयकम् उपदेशं करोति तर्हि तस्य स्वात्मनि तद् नास्ति इति कारणात् तस्य वाक्ये अपि सामर्थ्यं न भवति अतः कश्चन जनः यत् वदति तत् सर्वमपि सत्यं भवति कारणं किम् तस्य आचरणं जीवनं व्यवहारः हृदयं सर्वत्र सत्यं विद्यते अतः तस्य एकमपि वाक्यं जगति सत्यं भवति कारणम् एतदेव अस्ति अतः यस्य हृदये शुद्धिः नास्ति मनसि शुद्धता नास्ति तस्य वाक्यमपि शुद्धं न भवति तत्रापि छलं कापट्यं भवति छलं कापट्यं नास्ति चेत वाक्ये तस्य सामर्थ्यमपि नास्ति एवं अवरेण नरेण यदि एषः आत्मधर्मः एषः अर्थात आत्मा यदि उच्यते यदि प्रोच्यते यदि कथ्यते तर्हि बहुधा चिन्त्यमानः बहुधा बहुप्रकारेण विचारं करोति सः बहुप्रकारेण इत्युक्ते भाष्ये उच्यते आत्मा अस्ति आत्मा नास्ति देहः आत्मा इन्द्रियाणि आत्मा मनः आत्मा इति भिन्न भिन्न रूपेण चिन्त्यमानं भवति अतः बहुधा चिन्त्यमानमपि न एष आत्मा न सुविज्ञेयः एषः आत्मा तेन सुविज्ञेयः
न भवति इत्यर्थः। परन्तु तद् विपरीतम् अनन्य प्रोक्ते न अन्येति अनन्येन कश्चन अन्यः यः आत्मज्ञानी अस्ति सः यदि वदति तर्हि गतिरत्र नास्ति। अत्र गतिः नास्ति इत्युक्ते अवगतिरेव अस्ति, ज्ञानम् अस्ति एव। तादृशः कश्चन जनः वदति चेत् निश्चयेन अवगम्यते। किमर्थम् एवम्? एष आत्मा अणीयान्, अर्थात अणोः अणीयान् अस्ति, सूक्ष्म अपेक्षयापि सूक्ष्मतमम्। एतस्मात् कारणात् अणुप्रमाणात् अर्थात अत्यन्तम् अणु इत्यस्मात् कारणात् अतर्क्यम् इत्युक्ते एतस्मिन् विषये ऊहः कर्तुं न शक्यते। एवं स्यात् एवं स्यात् एवम् अस्ति इति ऊहः कर्तुं न शक्यते। तर्कस्य अप्रतिष्ठा अस्ति, तर्कद्वारा अपि सिद्धं कर्तुं न शक्यते इत्यर्थः। यतः आत्मनः स्वरूपं तादृशमस्ति येन अत्र केवलं शब्द प्रमाणमेव उपयुज्यते। अन्य प्रमाणद्वारा आत्मनः बोधः अवबोधनं न शक्यते इति तात्पर्यमस्ति। अवरेण नरेण इत्युक्ते अज्ञानेन पुरुषेण, तादृशेन पुरुषेण, हीनेन नरेण, प्राकृत बुद्धिना इत्यर्थः। प्रोक्तः इत्युक्ते उक्तः, एषः, एषः इत्युक्ते आत्मधर्मः, आत्मज्ञानम् बहुधा चिन्त्यमानः, अस्ति नास्ति इति कृत्वा बहुप्रकारेण विचार्यमाणः, न सुविज्ञेयः, सुष्ठु विज्ञेयः न भवति। अनन्य प्रोक्ते अर्थात आत्मज्ञानिना आत्मसाक्षात्कृत व्यक्त्या तेन जनेन प्रोक्ते उक्ते सति गतिः अत्र नास्ति। अत्र आत्मज्ञान विषये, आत्मप्राप्ति विषये गतिः इत्युक्ते अन्या गतिः नास्ति, अवगतिः एव अस्ति, ज्ञानमेव अस्ति। अणीयान् अर्थात अणु अपेक्षया अपि सूक्ष्मम्, अणुप्रमाणात् अर्थात एतस्य प्रमाणं किम् अति सूक्ष्मम्, इंद्रियादीनां विषयः न भवति। एतस्मात् अतर्क्यम् अर्थात तर्कद्वारा अपि ऊहां कर्तुं न शक्यते इति शब्दशः अर्थः। तात्पर्यं किमस्ति? यः आत्मज्ञानी अस्ति, श्रोत्रियः ब्रह्मनिष्ठः अस्ति, आत्मसाक्षात्कारकृत व्यक्तिः अस्ति, तस्य मनसि आत्मनः ब्रह्म विषये स्पष्टता अस्ति। यदि स्पष्टता अस्ति तर्हि एव सः स्पष्टतया अवबोधनमपि कर्तुं शक्नोति। यदि कश्चन स्पष्टतया मार्गं न जानाति तदा सः स्पष्टतया वक्तुमपि न शक्नोति। यदि अस्माकं पुरतः कश्चन मार्गे बहुवारं भवति, कस्यचित् यानं स्थगितं, मार्गे दृष्टः, इदानीं सः अस्मान् पृच्छति भवान् किमपि जानाति वा इति यानस्य विषये। तदा सः किं करोति? किंचित् तत्र पुरतः पृष्ठतः उद्घाट्य किंचित् परीक्षणं करोति, पश्यति, परन्तु सः तावदेव जानाति, इतोपि स्पष्टं तस्य नास्ति। अतः सः तत्र स्पष्टतया वक्तुं न शक्नोति। यदि कश्चन यन्त्राणां ज्ञाता अस्ति तर्हि सः अत्र किम् इति सर्वं बोधयितुं शक्नोति, अवबोधयितुं शक्नोति। सामान्यम् अस्माकं पुरतः प्रत्यक्षम् उदाहरणमस्ति।
यस्मिन् विषये यस्य जनस्य सम्यक् ज्ञानम् अस्ति सः एव तत् सम्यक् बोधयितुं शक्नोति न अन्यः। तथैव आत्मनः विषये अपि अस्ति। आत्मज्ञानं यस्य सम्यक्तया अस्ति सः एव आत्मनः विषये सम्यक् बोधयितुं शक्नोति, अन्यथा किमपि किमपि बोधयति। अस्माकं मृत्युलोके समस्या का इत्युक्ते अहं न जानामि इति न कोऽपि वदति, अहं जानामि इत्येव सर्वे वदन्ति। केषुचित् क्षेत्रेषु तथा अस्ति, बहु आश्चर्यं भवति। डॉक्टर्स अहं न जानामि इति न वदन्ति एव, अहं जानामि इत्येव वदन्ति, अतः औषधं यच्छन्ति। परन्तु यदा समस्या तादृशी भवति, ते यदि अत्र किञ्चिदपि इतस्ततः भविष्यति तर्हि अस्माकं वृत्तिः गमिष्यति। कदाचित् कारागारः अपि भविष्यति इति भयेन ते वदन्ति भवान् अन्यत् एक्स्पर्ट् पश्यतु, तद्विषये यः तज्ञः अस्ति तादृशम् अन्यं जनं पश्यतु। अतः मेडिकल क्षेत्रे इदानीं सः वैद्यः अन्यं जनं द्रष्टुं वदति। आयुर्वेद क्षेत्रे इतोपि नास्ति। यथा मेडिकल क्षेत्रे वैद्यः यदि कुत्रचित् किमपि दोषं करोति तस्य कारागारः अस्ति, आयुर्वेद क्षेत्रे कारागारः नास्ति। अतः आयुर्वेद क्षेत्रे इतोपि सः साहसं करोति, अहं सर्वं जानामि इत्येव वदिष्यति। केचन सन्ति सर्वं जानन्ति, ते सम्यक् कुर्वन्ति, परन्तु ये न जानन्ति तेपि वदन्ति। एषा समस्या अस्ति। आत्मनः विषये तु इतोपि समस्या अस्ति। आत्मज्ञानं भवान् सम्यक् ददाति, अति उत्तमं। न ददाति चेत् भवतः किं दण्डनं? किमपि दण्डनं नास्ति। पोलीस् केस् कर्तुं शक्यते वा? न शक्यते। अर्थात् किमपि वदतु। अतः भिन्नं भिन्नं पैकेज अस्ति। कुण्डलिनी जागरणस्य पैकेज, अहं कुण्डलिनी जागरणं कारयिष्यामि इति कैंप कुर्मः, भवान् महान् योगी भविष्यति। ट्रांस तावत् पर्यन्तमपि पाठयितुं सिद्धाः सन्ति। नेत्रे निमील्य उपविशतु, सदा सर्वदा विषय चिंतनम् एव करोति, सः आत्मचिन्तनं कथं कर्तुं शक्नोति? परन्तु किमस्ति, तस्मिन् समये एकाग्र बुद्धिः भवति, विषयं विहाय अन्यत् किमपि चिन्तनं न करोति। यतः किं चिन्तयति, इदानीम् अहम् ईश्वरं प्राप्तवान् इति। अथवा किमस्ति, विषय चिन्तनं न भवति, किमपि चिन्तनं नास्ति, तस्मिन् समये निद्रा आगच्छति, परन्तु तन्द्रा अस्ति, निद्रा नास्ति। अतः सः स्वयमपि अवगन्तुं न शक्नोति निद्रितवान्, अन्यः अपि अवगन्तुं न शक्नोति निद्रितः। सः किं चिन्तयति, अहं तु पारं गतवान्, ट्रांस गतः इति तदेव चिन्तयति। अतः अहं सम्यक् इदानीं स्वात्मानं जानामि इति सम्यक् ध्यानं करोमि, मम आत्मचिन्तनम् अभवत् इति चिन्तयति। परन्तु यदा आत्मनः विषये एव न जानाति, आत्मा इत्युक्ते स्वरूपेण कथम् अस्ति, तदा कथं ध्यानं कर्तुं शक्नोति? यस्मिन् विषये जानाति तत् कर्तुं शक्नोति, न जानाति चेत् किं कर्तुं शक्नोति? अतः आत्मा एवं, आत्मा एवं, आत्मा एवं एवं वदन्ति। इदानीम् आत्मा न दृश्यते, अतः आत्मा नास्ति इत्यपि वदन्ति। बहु ध्यानं कृत्वा अन्ततो गत्वा किं दृष्टं? सर्वं ब्लैंक एव अस्ति, किमपि नास्ति, सर्वं शून्यं शून्यं, सर्वं शून्यं शून्यम्। आत्मा इत्युक्ते किं नास्ति एव। अतः आत्मा अस्ति, आत्मा नास्ति, इंद्रियादयः आत्मरूपेण इत्यादि रीत्या चिन्तयन्ति। अतः बहुधा चिन्त्यमानः सः आत्मज्ञानं न प्राप्नोति, सः वक्तुं न शक्नोति, सः प्राप्तुं न शक्नोति। परन्तु यः
सम्यक् आत्मज्ञान विषये साक्षात्कृतः अस्ति, सम्यक् बोधः अस्ति, सम्यक् बोधयितुं शक्नोति, तादृशः यः न अन्यः इत्युक्ते यः आत्मनः न अन्यः आत्मा एव इत्यर्थः। तादृशः यदि बोधयति तर्हि न अन्यगतिः इत्युक्ते अन्यलोकानां गतिः इति न। का गतिः अस्ति? अवगतिरेव अस्ति, ज्ञानमेव अस्ति, ज्ञानं प्राप्नोति एव। एवं एषः अनुप्रमाणात् अतर्क्यः आत्मा, यतः आत्मा अणुरपेक्षया अपि अणुः, बृहदपेक्षया अपि बृहत्। एवं स्पष्टतया यः यदि कश्चन उत्तरं वदति आत्मा कथमस्ति? सुसूक्ष्मः, सूक्ष्मतरः इत्युक्ते यावद् सूक्ष्म विषये वयं कल्पनां कर्तुं शक्नुमः, अस्माकं बुद्धिः सूक्ष्मम् इति यावत् कल्पयितुं शक्नोति ततोपि अधिकं सूक्ष्मम्। तथैव अणोः अणीयान् इति एकम् आत्मा महतो महीयान्, एषः एव आत्मा सूक्ष्माति सूक्ष्मः महत् अपि महत् इत्युक्ते एवं कथं भवति? कश्चन वदति वने अहम् एकं बहु विशालं सर्पं दृष्टवान्। एवं सः सर्पः बहु विशालः। इदानीं बहु विशालः इति वक्तुं शक्यते, परन्तु सः सर्पः बहु सूक्ष्मः अपि आसीत् इति वक्तुं शक्यते। सः सर्पः बहु लघु बहु विशालः। एवं जीवने केनापि न दृष्टम्। एवं ब्रह्म विषये अवगन्तुं न शक्यते। ब्रह्म किं मायावी अस्ति? कदाचित् बहु विशालं भवति, कदाचित् लघु भवति, कदाचित् दृश्यते, कदाचित् न दृश्यते। एवं नास्ति। ब्रह्म यदि कदाचित् न दृश्यते तर्हि ब्रह्म नास्ति एव। ब्रह्म यदि कदाचित् दृश्यते कदाचित् न दृश्यते तर्हि स्पष्टं नास्ति एव। ब्रह्म तु सदा सर्वदा सर्वकालेषु अस्ति इति शास्त्राणि वदन्ति। अतः तद्विषये एवं ऊहां कर्तुं न शक्नुमः। एवं लघु अस्ति, एवं बृहदस्ति, अथवा एवं अस्ति, एवं नास्ति। वास्तविकं स्वरूपम् अवगन्तुं चेत् ब्रह्म बहुबृहदस्ति वा? आम्, बहुबृहदस्ति। कथं? सर्वव्यापकम् अस्ति। सर्वव्यापकम् अस्ति चेत् सः ब्रह्म, तद् ब्रह्म सूक्ष्ममपि अस्ति, अर्थात सर्वतः अपि सूक्ष्मं, सूक्ष्मत्वमपि अस्ति। यदि सूक्ष्ममपि अस्ति, बृहदपि अस्ति, तर्हि मध्ये चिन्तनीयं भवति। आकारत्वेन यद् बृहत्त्वम् इति उच्यते सा बृहत्ता ब्रह्मणि तस्य सर्वव्यापकत्वेन अस्ति। सर्वत्र अस्ति, सर्वव्यापकम् अस्ति। सर्वं यत् किमपि बृहत् दृश्यते तत् तस्मिन्नेव अस्ति, न तु अन्यत्र इति अवगन्तव्यं भवति। सर्वव्यापकत्वेन सुसूक्ष्मम् अपि अस्ति। एवं कश्चन यः जानाति सः बोधयितुं शक्नोति, अन्यथा कथं बोधयेत्? अतः एतदात्मज्ञानं तथा अस्ति। भाष्यं पश्यामः। न हि नरेण मनुष्येण अवरेण प्रोक्तः न हि नरेण अवरेण प्रोक्तः अवरेण हीनेन प्राकृत बुद्धिना इति एतत् उक्तः एषः आत्मा यं त्वं मां पृच्छसि
न हि सुष्ठु सम्यक् विज्ञेयः विज्ञातुं शक्यः न हि सुष्ठु सम्यक् विज्ञातुं शक्यः यस्मात् बहुधा अस्ति नास्ति कर्ता अकर्ता शुद्धः अशुद्धः यस्मात् बहुधा अस्ति कर्ता अकर्ता शुद्धः अशुद्धः इत्यादि अनेकधा चिन्त्यमानः वादिभिः इत्यादि अनेकधा चिन्त्यमानः वादिभिः तदा चिन्त्यमानः वादिभिः न हि नरेण न नरेण अवरेण प्रोक्तः इति शब्दान् स्वीकृत्य भगवान् भाष्यकारः बोधयति। न हि न नरेण अर्थात नरेण न शक्यते अर्थात न हि नरेण नरेण इत्युक्ते मनुष्येण नरः मनुष्यः अवरेण अवरेण नरेण प्रोक्तः अवरेण इत्युक्ते हीनेन हीनेन इत्युक्ते प्राकृत बुद्धिना अर्थात यस्य बुद्धिः केवलं प्रकृतं प्रकृतिं सृष्टिं तावदेव जानाति। किम् अहं मनुष्यः अहं स्त्री अहं पुरुषः अहं गच्छामि अहं करोमि मया कृतम् एते मम अहं तेषाम् अहम् अमुकः अमुकं पठितवान् इत्यादि एतत् सर्वं यः जानाति एतत् सर्वं किमस्ति जागतिकमस्ति जगत् सम्बद्धं प्राकृतिकमस्ति प्रकृतिरेव अस्ति। अतः तादृशं ज्ञानं सर्वेषां मनुष्याणाम् अस्ति। भोजनं करणीयं कदा करणीयं किं करणीयं कथं करणीयं जानन्ति। पक्षिणः अपि तावत् जानन्ति पशवः अपि जानन्ति। अतः तत्सर्वं तेषां प्रकृतिसम्बद्धमेव ज्ञानमस्ति प्राकृतिकं ज्ञानमस्ति। अतः सा बुद्धिः अर्थात प्राकृतिकी बुद्धिः जगत् संबद्धा बुद्धिः येषाम् अस्ति ते सर्वे प्राकृत बुद्धि अर्थात प्राकृत बुद्धिना तेन अवरेण मनुष्येण इत्युक्ते आत्मज्ञान विषये न सम्यक् श्रुतवन्तः न पठितवन्तः न चिन्तितवन्तः न जानन्ति इत्यर्थः। तादृशः ये अज्ञानिनः प्राकृत बुद्धिनः इत्युक्ते आत्मज्ञानम् अस्ति चेतेव ज्ञानी। अन्यथा केवलं जगतः ज्ञानं चेत् सः ज्ञानी इति न उच्यते अज्ञानी एव अस्ति। यतः तादृशमेव तस्य ज्ञानमस्ति यत् सर्वं वास्तविकं नास्ति मिथ्या ज्ञानमस्ति भ्रमज्ञानमस्ति इत्यर्थः। एतस्मात् कारणात् सम्पूर्णं ब्रह्माण्डं तद्विषये सर्वमपि जानाति चेदपि ब्रह्माण्डं स्वयं मिथ्या रज्जुसर्पवत् अतः तस्य ज्ञानमपि मिथ्या एव। तस्मात् तादृशं ज्ञानं मिथ्या ज्ञानम् इत्यस्मात् तद् ज्ञानं ज्ञानमिति न उच्यते। मूलं ज्ञानं तु तदेव अस्ति आत्मज्ञानं ब्रह्मज्ञानमेव ज्ञानमिति उच्यते। अतः ज्ञानाज्ञानदृष्ट्या अज्ञानं जानन्ति ते ज्ञानिनः अपि अज्ञानिनः एव भवन्ति। केवलम् आत्मानं ब्रह्म जानन्ति ते एव ज्ञानिनः इति उच्यते। अतः प्राकृत बुद्धि इत्युक्ते अज्ञानी एव। इदानीम् एषः आत्मा अवरेण प्रोक्तः न सुविज्ञेयः इति विषयं वदति। तर्हि कः आत्मा इति कस्मिन् विषये? यमराजः यदुक्तवान् वदन् अस्ति तदेव भगवान् भाष्यकारः इदानीं स्मारयन् वदति त्वं मां पृच्छसि अर्थात यस्य आत्मनः विषये यम् आत्मानं त्वं मां पृच्छसि
आत्मज्ञानमेव तृतीय वररूपेण सः इष्टवान् अस्ति। एषः आत्मा न हि सुष्ठु, सुष्ठु इत्युक्ते सम्यक्, सम्यक् इत्युक्ते अस्माकं पुरतः यत् वस्तु अस्ति तत् वस्तु तस्मिन् विषये सर्वेषामपि अभिप्रायः यदि एकः एव अस्ति तर्हि सम्यक्। यदि मम अभिप्रायः भिन्नः, भवतः अभिप्रायः भिन्नः, भवत्याः अभिप्रायः भिन्नः, तर्हि तत्र अभिप्रायभेदेन तत् सम्यक् इति वक्तुं न शक्यते। अर्थात् कः सम्यक् वदति, कः अभिप्राययोग्यः, तदा प्रश्नः भवति। अतः एकः एव अभिप्रायः यदा भवति तदा एकः अभिप्रायः अपि स्पष्टतया कदा भवति, यदा वयं स्वनेत्राभ्यां पश्यामः, स्वकर्णाभ्यां शृणुमः, कः गन्धः इति स्वनासिकया यदा अनुभवामः, कः रसः इति स्वजिह्वया यदा अनुभवामः, पात्रम् उष्णमस्ति अथवा शीतमस्ति इति कदा अनुभवामः, यदा तस्य स्पर्शं कुर्मः। अतः स्वत्वगिन्द्रियेणेव तस्य अनुभूतिः। एवं इन्द्रियाणां द्वारा इत्युक्ते प्रत्यक्षतया यत् पश्यामः तद् विषये सुष्ठु इति वक्तुं शक्नुमः। इत्युक्ते स्वानुभूतम् इति वक्तुं शक्नुमः। अतः सुष्ठु इत्युक्ते सम्यक्, सम्यक् विज्ञेयः। आत्मा तु तथा इंद्रियादिद्वारा अवगन्तुं न शक्यते एव। अतः सम्यक् ज्ञातम् इति वक्तुं न शक्नोति। परन्तु आत्मनः ज्ञानं न संभवति इत्यपि नास्ति। इंद्रियाणां द्वारा न संभवति, मनसा न संभवति, बुद्ध्या न संभवति, परन्तु मनबुद्धि द्वारा सम्यक् रूपेण चिन्तनेन संभवति। अतः अहं स्वयं नास्मि इति वक्तुं न शक्यते, परन्तु अहं स्वयं अकर्ता इति वक्तुं क्लेशः अस्ति। किमर्थम्? अहं धावनं कुर्वन्नस्मि, अहं कार्यं कुर्वन्नस्मि इति मम कृते एषः अनुभूतः विषयः अस्ति। अतः तत्र चिन्तनीयं भवति। वस्तुतः यः करोति सः कर्ता अस्ति अथवा यः न करोति सः आत्मा, यः करोति सः आत्मा, यः न करोति सः आत्मा इति चिन्तनीयं। शास्त्राणि किं वदति? आत्मा अकर्ता, अनुभवः कः? अहं कर्ता, आत्मा अहं कर्ता। एवं सम्यक्तया यदि तस्य बोधनम् अभवत्, अहम् अकर्ता चेत केन प्रकारेण, अहं कर्ता चेत केन प्रकारेण, अहं कः? कर्तृत्वेन अहं कर्ता इति उच्यते, परन्तु कर्तृत्वं मयि नास्ति तादृशः अहम्। अकर्तृत्वेन अहम् अकर्ता इति उच्यते, मयि अकर्तृत्वं नास्ति तस्य कारणम् इति स्पष्टं यदि सर्वं सः जानाति, तर्हि इन्द्रियादिद्वारा यद्यपि न ज्ञातं तथापि तस्य ज्ञानं तु स्पष्टमस्ति एव। अतः सुविज्ञेयत्वं तदा एव वक्तुं शक्यते। परन्तु सुविज्ञेयः इत्युक्ते इन्द्रियादिद्वारा विज्ञेयः न इति भावः। अतः एषः आत्मा सुष्ठु सम्यक् विज्ञेयः इत्युक्ते विज्ञातुं शक्यः न भवति। किमर्थं न भवति? यतः यः बोधयति सः स्वयमेव न जानाति। यथा वैद्याः तस्य ज्वरः न गच्छति चेत् गुलिका परिवर्तनं कुर्वन्ति। इदानीम् औषधं परिवर्तयामः, पुनः न गतं चेत् गुलिका परिवर्तनं। 10 गुलिकाः परिवर्त्यपि न गतं चेत् इदानीं टेस्ट् कारणीयं भविष्यति, किञ्चित् भिन्नमेव अस्ति, किञ्चित् पृथक् कारणम् अस्ति। किमर्थं? यतः कारणं निदानम् इत्येव न ज्ञातम्।
अतः निदानं यावत् काल पर्यन्तं न प्राप्यते तावत् काल पर्यन्तं तस्य उपायः अपि न लभ्यते, औषधमपि न लभ्यते। एवमेव अहम् इति मूलं यदस्ति आत्मा इति तद् ज्ञातुं यावत् कालपर्यन्तम् अनात्मा इत्युक्ते कः इति न ज्ञातम्, आत्मनः स्वरूपं किमिति न ज्ञातं, तदा अहं कः इति कथं ज्ञातुं शक्यते। अतः यस्मात्, यस्मात् इत्युक्ते यस्मात् कारणात्, कस्मात् कारणात् विज्ञातुं न शक्यः, बहुधा, बहुधा इत्युक्ते बहुप्रकारेण, बहुप्रकारेण इत्युक्ते अस्ति नास्ति इति एकः प्रकारः, आत्मा अस्ति आत्मा नास्ति इत्युक्ते कश्चन वदति आत्मा नास्ति, कश्चन वदति आत्मा अस्ति, आत्मा अस्ति परन्तु देहः एव आत्मा अस्ति इति लोकायतिकाः वदन्ति। केचन वदन्ति आत्मा अस्ति, आत्मा अस्ति परन्तु आत्मा कर्ता नास्ति, आत्मा कर्ता नास्ति। केचन वदन्ति न न आत्मा कर्ता अस्ति, केचन वदन्ति न न आत्मा कर्ता नास्ति, आत्मा भोक्ता अपि नास्ति। केचन वदन्ति न न आत्मा कर्ता तु नास्ति परन्तु भोक्ता अस्ति। एतत् केचन केचन इति वदामि, तदा अत्र नैयायिकाः, एतेषां सर्वेषां तत्र प्राचीननैयायिकाः नव्यनैयायिकाः एतेषां सर्वेषाम् अत्र समावेशः अस्ति, बौद्धाः अपरे लोकायतिकाः इति बहवः वादिनः सन्ति। अतः अत्र भाष्ये एतस्मिन् वाक्ये अन्ते अस्ति वादिभिः बहुधा अनेकधा चिन्त्यमानः। एते वादिनः, वादिनः इत्युक्ते एकैकं वादं स्वीकृत्य अस्ति वादः नास्ति वादः स्याद् वादः, स्याद् वादः इत्युक्ते जैनानाम् अस्ति नास्ति, अस्ति नास्ति, नास्ति अस्ति, अस्ति स्यात् नास्ति स्यात् इत्यादि कृत्वा स्यादवादः इति उच्यते। अतः स्यादवादः, अस्तिवादः, नास्तिवादः, अस्ति नास्ति वादः, एवं भिन्न भिन्न मताः सन्ति। ते तथा वादिनः एवं चिन्तयन्ति। आत्मनः एवं चिन्तनं कृतं चेत् कथम आत्मज्ञान पर्यन्तं गन्तुं शक्यते। बहुधा अस्ति नास्ति इति चिन्तनं, केचन कर्ता अकर्ता इति चिन्तनं। कर्ता अकर्ता अर्थात आत्मना यत्किमपि कार्यमस्ति तस्य कार्यस्य आत्मना आशयः अस्ति, आत्मा द्वारा एव क्रियते, आत्मा एव करोति इति आत्मा कर्ता अस्ति। अतः केचन वदन्ति न न आत्मा अकर्ता अस्ति, शुद्धः अशुद्धः, केचन शुद्धः अर्थात क्रियाफलम इत्यादिकं सर्वं प्राप्नोति, दुःखं प्राप्नोति, तस्मात् अशुद्धः। आत्मनि क्रियाफलम इत्यादिकं सर्वं किमपि नास्ति इति विचिन्त्य वदन्ति आत्मा शुद्धः, आत्मा शुद्धः अशुद्धः इत्यादि अनेकधा चिन्त्यमानः, अनेक प्रकारेण इति, एवं अनेकधा तेषां चिन्तनमस्ति। केषां चिन्तनमस्ति? वादिनां, बहवः मतावलम्बिनः सन्ति, एवं प्रकारेण आत्मनः विषये ते चिन्तयन्ति। एवं चेत् ते सर्वे अवरपुरुषाः, न तु आत्मज्ञानिनः। आत्मज्ञान अपेक्षया अनात्मज्ञानिनः एव सन्ति। तेषां द्वारा आत्मनः बोधः क्रियते चेदपि आत्मा नावगम्यते एव इत्यर्थः। एवं चेत् समाजे तु बहवः तादृशाः सन्ति, सर्वेषाम् एकैकं प्रोजेक्ट् अस्ति। मया किं करणीयम्, अहं कथम् अवबुद्धुं शक्नोमि, मम एषा समस्या। कथं पुनः सुविज्ञेयः इत्युच्यते। कथं पुनः सुविज्ञेयः इत्युच्यते। अनन्य प्रोक्ते
अनन्य प्रोक्ते प्रोक्ते अनन्येन अपृथक्दर्शिना आचार्येण अनन्येन अपृथग्दर्शिना आचार्येण प्रतिपाद्य ब्रह्मात्मभूतेन प्रतिपाद्य प्रतिपाद्य ब्रह्मात्मभूतेन प्रोक्त उक्त आत्मनि प्रोक्त आत्मनि संधि कारणात् तथा अस्ति प्रोक्ते उक्ते आत्मनि संधि विच्छेदेन सह प्रोक्ते प्रोक्ते उक्ते आत्मनि गतिः अनेकधा गतिः गतिः अनेकधा अस्ति नास्ति इत्यादि लक्षणा चिंता गतिः अस्ति नास्ति नास्ति इत्यादि लक्षणा चिंता गतिः गतिः अत्र अस्मिन् आत्मनि नास्ति अस्मिन् आत्मनि नास्ति नास्ति न विद्यते न विद्यते विद्यते सर्वविकल्प गति प्रत्यस्तमितत्वाद् आत्मनः सर्वविकल्प गति प्रत्यस्तमितत्वादात्मनः आत्मनः यस कथं पुनः सुविज्ञेयः अर्थात एषः आत्मा एवं चेत वादिभिः बहुधा चिन्त्यमानः एवं चेत कथं पुनः सुविज्ञेयः भविष्यति अहं कथं स्वात्मानम् अवगन्तुं शक्ष्यामि शक्यते कदा अनन्य प्रोक्ते आत्मावगमनं शक्यम् अनन्य प्रोक्ते इत्युक्ते अनन्येन अर्थात अपृथक्दर्शिना इत्युक्ते येषां ज्ञानं कथमस्ति अपृथक्दर्शित्वम् इत्युक्ते अहं मम इति यः बोधः अहं कः इति तत्र साक्षात् आत्मना सह एव तस्य बोधः अस्ति न तु अनात्मभिः सह यदि अनात्मभिः सह पश्यति तदा कथं पश्यति अमुकः पुरुषः अमुकः स्त्री अमुकः पशुः शुनकः गजः इत्यादि प्राणिषु भेदः अचर प्राणिषु अचलेषु वृक्षः इत्यादि रीत्या पर्वतादयः जडत्वेन चेतनत्वेन भेदः स्त्रीत्वेन पुंत्वेन भेदः अर्थात सर्वविधं भेदं स्वीकृत्य यः पश्यति सः आत्मनः पृथक् एव पश्यति आत्मनः पृथक् यदा एवं सर्वं जगत् संपूर्णं सृष्टि संपूर्णा यदा एवं तेन दृश्यते तदा सः पृथक्दर्शी अस्ति यदि आत्मैवेदं जगत् सर्वं आत्मा एव इदं सर्वम् इति ज्ञानं यदि तस्य अस्ति सः अपृथक्दर्शी अस्ति एवं देहेन्द्रियादि विषये अपि देहः इन्द्रियाणि एतत् सर्वं देहम् अधिकृत्य यदा अहम् आत्मानं पश्यामि तदा मम देहः इति भविष्यति मम इन्द्रियाणि इति भविष्यति एवमेव अन्यस्य देहः अन्यस्य इन्द्रियाणि भविष्यन्ति परन्तु देहेन्द्रियं सर्वं किमस्ति एतत् माया कार्यं प्राकृतिकं भूतभौतिकम् इति पश्यति माया कार्यम् इति पश्यति चेत् भूतभौतिकम् इति पश्यति चेत् भूतं किं भौतिकमेव भूतं भूतं किमिति पश्यति चेत् एतत् सर्वं यत् किमपि उत्पन्नमिति वास्तविकतया नोत्पन्नमेव यथा समुद्रे तरंगाः वीचयः बुद्बुदाः फेनाः भिन्न भिन्न रूपेण दृश्यमानं सर्वं जलमात्रमेव तथैव ब्रह्मांडे सर्वेपि उपाधयः सर्वमपि दृश्यमानं जगत् सर्वं बुद्बुदवत्
तरंगवत फेनवत ब्रह्म मात्रमेवस्ति। ब्रह्म एव जगतः अभिन्न निमित्त उपादान कारणमस्ति। अर्थात सर्वं ततः एव आगतं तत्रैव समवलीयते तस्मिन्नेव स्थितम्। अतः जगतस्य पारम् उत्पत्तिः लयः सर्वमपि परमात्मनि एव अस्ति इति बोधः यदा तस्य भवति तदा तस्य अभिन्नता इति। एवं अपृथक्दर्शी सः आचार्यः। एवं एतादृशः अपृथक्दर्शी तत्त्वदर्शी ज्ञाता यः आचार्यः अस्ति तेन आचार्येण प्रोक्ते सति उक्ते सति कीदृशः आचार्यः? प्रतिपाद्य ब्रह्मात्मभूतः। तेन प्रतिपाद्य ब्रह्मात्मभूतेन आचार्येण प्रतिपाद्यं यत् ब्रह्म अर्थात अहम यस्य आत्मनः विषये प्रतिपादनं कुर्वन्नस्मि सः आत्मा मया प्रतिपाद्यः अस्ति। ब्रह्म ज्ञानं यदि यच्छन्नस्ति आचार्यः कश्चन तदा तस्य आचार्यस्य द्वारा प्रतिपादनं ब्रह्मणः क्रियते। अतः यस्य प्रतिपादनं क्रियते तत् प्रतिपाद्यं तस्मात् ब्रह्म प्रतिपाद्यमस्ति। अतः प्रतिपाद्यं ब्रह्म यदस्ति तद अहम् इति अहं ब्रह्मास्मि इति बोधा एव आत्मभूतत्वेन अर्थात प्रतिपाद्यं ब्रह्म आत्मा अहमेव इति रूपेण यस्य बोधः अस्ति सः प्रतिपाद्य ब्रह्मात्मभूतः। तेन प्रतिपाद्य ब्रह्मात्मभूतेन आचार्येण प्रोक्ते सति उक्ते सति आत्मनि आत्मनः विषये गतिः। गतिः इत्युक्ते अनेकधा। अनेकधा इत्युक्ते आत्मा अस्ति आत्मा नास्ति, आत्मा कर्ता आत्मा अकर्ता, आत्मा शुद्धः आत्मा अशुद्धः, देहः आत्मा, इंद्रियाणि आत्मा, बुद्धिः आत्मा, अन्योन्तरात्मा। एवं यत् किमपि चिन्त्यमानम् अस्ति सर्वं तदेव अस्ति भिन्न भिन्नं ज्ञानं भिन्न भिन्ना गतिः। अनेकधा या गतिः अस्ति सा गतिः अर्थात अस्ति नास्ति इत्यादि लक्षणा या चिंता। चिंता इत्युक्ते चिन्तनं। यथोक्त प्रतिपाद्य विषयं तस्मिन् विषये संशयः संशय निराकरणाय विचारः चिन्तनं तदेव चिंता इति उच्यते। चिंता इत्युक्ते टेन्शन इति न। टेन्शन अपि चिन्तन चिन्तनादेव आगच्छति। यतः बहुविधं चिन्तनं करोति तस्मात् तस्य टेन्शन अस्ति। परन्तु चिंता इत्युक्ते टेन्शन न। चिंता इत्युक्ते चिन्तनं विचारः। सः एव विचारः यदा तस्य हस्ते न भवति तदा तदेव टेन्शन भवति। यदि विचारः हस्ते अस्ति बुद्धिजीवी अस्ति विवेकदृष्ट्या विचारं करोति तदा टेन्शन नागच्छति तस्य निराकरणं भवति। यतः टेन्शन नागच्छति निराकरणं न भवति तस्मात् टेन्शन आगच्छति। अतः चिन्तनं हस्तात् गच्छति निराकरणं नागच्छति टेन्शन तदेव सः अर्थः। सा चिन्ता गतिः अत्र नास्ति अत्र अस्मिन् आत्मनि नास्ति अर्थात सा चिंतना सा चिंता तच्चिंतनं किं तच्चिंतनम् आत्मा अस्ति नास्ति कर्ता अकर्ता शुद्ध अशुद्ध इति सर्वं किमस्ति सा गतिः अत्र अस्मिन् आत्मनि नास्ति। तर्हि का गतिः अस्ति? नास्ति इत्युक्ते न विद्यते। का गतिः अस्ति? सर्वविकल्प गति प्रत्यस्त मितत्वाद आत्मनः। आत्मा कथमस्ति? सर्वगति विकल्प सर्वविकल्प गति प्रत्यस्तम इत्युक्ते सर्वे विकल्पाः अस्ति नास्ति इत्यादयः विविधं चिन्तनं गतिः सर्वमपि आत्मतत्वे समवलीयन्ते। अर्थात अत्र आत्मनः ज्ञाते सति आत्मनः ज्ञानं प्राप्तं चेत् सर्वेपि विकल्पाः समाप्ताः भवन्ति। सर्वमपि कथमस्ति? यथा समुद्रः इति उच्यते नदी इति उच्यते। समुद्रेषु सरोवरेषु वीचिः तरङ्गः बुद्बुदः फेनः इत्यादिकं सर्वम् उच्यते। अन्ततो गत्वा जलमात्रमेव। तदेव जलं महदाकारेण अस्ति चेत् समुद्रः, लघु आकारेण अस्ति चेत् सरोवरः। तदेव जलं वीचि आकारेण चेत् तरङ्गाकारेण चेत् वीचिः तरङ्गः। तदेव जलं बुद्बुदाकारेण चेत् बुद्बुदः,
फेनाकारेण चेत् फेनः जलमेव। एवमेव ब्रह्मांडं संपूर्णं तेज रूपेण अस्ति चेत् सूर्यः तदेव तेजं स्वीकृत्य शीतलं प्रकाशं यच्छति चेत् चन्द्रः। एवं सर्वत्र तस्यैव ब्रह्माण्डस्य ब्रह्माण्डे संपूर्णे तस्यैव ब्रह्मणः परमात्मनः एव स्थितिः स्वरूपम्। एवं तस्य अवबोधः भवति। एवं अवबोधः चेत् सर्वे विकल्पाः अर्थात सर्वविधचिन्तनं वैविध्यं सर्वं तत्र प्रत्यस्तमितम् इत्युक्ते लयं प्राप्नोति न तिष्ठति इत्यर्थः। यथा सर्पः दृश्यते स्म, सः सर्पः प्रत्यस्तः अस्तं गच्छति, कुत्र लयं प्राप्नोति, कुत्र रज्जु अस्ति तत्रैव। कथम एवं लयं प्राप्नोति इत्युक्ते तत्र डायल्यूट भवति इति दृश्यते वा? किंचन पदार्थः यदा डायल्यूट भवति तदा वयं पश्यामः। यथा शर्करा जले स्थापितः चेत् शनैः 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 किं भवति? डायल्यूट भवति। डायल्यूट भवति चेत् किं भवति? जलं मधुरं भवति खलु। यदा शर्करा जले मिश्रितं भवति तदा जलं मधुरं भवति वा न भवति? रज्जुः सर्पः सर्पः यदा डायल्यूट भवति तदा सर्पस्य विषं रज्ज्वायां भवेत् खलु। शर्करायाः माधुर्यं जले आगच्छति तर्हि सर्पस्य विषमपि रज्ज्वायाम् आगच्छेत्। अतः किं डायल्यूट भवति, कुत्र भवति? बस दृश्यते स्म न दृश्यते तावदेव, तदेव अस्ति प्रत्यस्तमिति ही। एवमेव जगत् संपूर्णं ब्रह्मांडे आत्मनि दृश्यते, केवलं दृश्यते तन्मात्रमेव इति। आत्मा सर्वविकल्पगति प्रत्यस्तमितत्वात्, अर्थात आत्मा तथा अस्ति यस्मिन् न केऽपि विकल्पाः न भेदाः न गतिः, आत्मा एव अवगतिः, तदेव संपूर्णं ज्ञानम् इत्यर्थः। शिष्टम् अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। आत्मज्ञानस्य आरम्भः तु इतोपि न अभवत् एव। एतत्तु किमस्ति, भोजनात् पूर्वं जनाः सूप् पिबन्ति, तादृशमेव अस्ति। क्षुधावर्धनाय आत्मा एवमस्ति इति केवलं ज्ञातुमेव। आत्मनः बोधः तु इतोपि अनन्तरमेव भविष्यति। धन्यवादः स्वामीजी। महोदय, इदानीं वादिभिः इत्यस्य पदस्य अर्थावगमने तत्र वादिभिः अन्यन्यरीत्या तादृशं तर्कं कुर्मः, वादं कुर्वन्ति, तेषां चिन्तनम् अन्यरीत्या अस्ति इति उक्तं भवता। तद् इदानीं द्वैतं विशिष्टाद्वैतम्, इदानीं वयम् अद्वैतं पठामः। विशिष्टाद्वैतवादिनः द्वैतवादिनः अपि अस्माकं अद्वैतवादी दृष्ट्या ते अपि अविद्या तादृशमेव इति अर्थम् आगच्छति वा? तद् कीदृशं भवति? अस्ति। अतः बहुनां मायायाः स्वीकृतिः प्रायः सर्वेषां कृते अस्ति। मायां सर्वे अङ्गीकुर्वन्ति, अतः मायापतिः ईश्वरः। ईश्वरः जगत्कर्ता इति प्रायः सर्वे स्वीकुर्वन्ति, अद्वैतिनः द्वैतिनः सर्वे। एवं किमस्ति, तत्र सर्वत्र किञ्चित् किञ्चित् विचारदृष्ट्या भेदः भवति। अतः केचन आत्मा इति जीवः इति पृथक्, ईश्वरः इति पृथक् तद्रूपेण स्वीकुर्वन्ति। केचन परमात्मा इति एकः एव, परन्तु परमात्मा एव
अत्र जीवरूपेण इति चेत् अंशरूपेण इति चिन्तयन्ति, परमात्मनः अंशः अस्ति। एवं भिन्न भिन्न रूपेण किंचित किंचित भेदः भवति। अतः बहुषु अद्वयं ब्रह्म इति स्वीक्रियते चेदपि तत्र जीवभेदं दृष्ट्वा किंचित भेदः कल्प्यते। अतः एवं विशिष्टं यदागच्छति तर्हि विशिष्टाद्वैतम्। अद्वैतम् अस्ति परन्तु किंचित विशिष्टम् अस्ति। अद्वैते किमपि विशिष्टं भवितुं नार्हति, अतः तदद्वैतमेव, परन्तु किंचित विशिष्टम् अस्ति, विशिष्टाद्वैतम् अस्ति। एवं भिन्न भिन्न अभिप्रायाः सन्ति। अभिप्रायाः इत्युक्ते मतं, तेषां मतं, तेषाम् एवं स्वीकरणम्, एवम् आत्मा इति कथनमस्ति। अतः भिन्न भिन्न मतं स्वीकृत्य तेषां कश्चन, अर्थात एका प्रक्रिया द्वारा एवं इति उपस्थापितं, तदेव उच्यते वादः। वादः इत्युक्ते कथनं, तथा ते वदन्ति इति तेषां वादः, तेषां कथनमस्ति। अतः कथनं स्वीकृत्य एव वादः, एकैकस्य वादः। अतः अद्वैतवादिनः, द्वैतवादिनः, विशिष्टाद्वैतवादिनः, द्वैताद्वैतवादिनः, एवं आत्मवादिनः, अनात्मवादिनः, एवं रूपेण, यथा जैनाः, बौद्धाः, तेपि सर्वे सन्ति। अतः षड्दर्शनानि सन्ति। षड्दर्शनानि यथा आत्मवादिनां, तथैव आत्मा नास्त्येव इति अनात्मवादिनामपि षड्दर्शनानि सन्ति। अतः केचन सर्वं ज्ञात्वा द्वादश दर्शनाचार्याः भवन्ति, केचन षड्दर्शनाचार्याः भवन्ति। अतः बहूनाम् उपाधिषु एवं दृश्यते द्वादश दर्शनाचार्याः, अर्थात् ते सर्वमपि पठितवन्तः सन्ति, सर्वाणि दर्शनानि। केचन षड्दर्शनानि, अस्मादृशाः एकमपि दर्शनं सम्यक् न पठितवन्तः, परन्तु अद्वैतं पठितवन्तः, आत्मानं ज्ञातवन्तः। अतः आत्मनः विषये स्पष्टकल्पना भवितुमर्हति। अन्यानि सर्वाणि दर्शनानि न दृष्टानि, न पठितानि, समयः तत्र न दत्तः। अतः अहं तु एकदर्शनाचार्यः इत्यपि न वदामि, षड्दर्शनानि तु दूरे सन्ति, परन्तु कथं तानि दर्शनानि फिट् न भवन्ति इति अवगन्तुं शक्यते। परं सर्वाणि अपि दर्शनानि आत्मावबोधे सहायकानि सन्ति। समये समये समयान्तरेण स्थिति अनुसारेण ते सर्वे, तानि सर्वाणि दर्शनानि सहायं कुर्वन्ति। अतः आत्मावबोधने एव सर्वेषां कार्यमस्ति। अतः एकमपि दर्शनम् अयोग्यं नास्ति, सर्वेषां स्थानमस्ति, सर्वेषां कार्यमस्ति। ते एव वादिनः इति उच्यन्ते। तेषां परस्परं यत् मतमस्ति, अभिप्रायः अस्ति, अभिप्रायं स्वीकृत्य तद्वादः। अतः तदेव एकैकस्य विषये ज्ञातव्यं चेत् अनन्तरं कक्षा स्वीकरणीया भवति। धन्यवादः। अतः गुरुजी धन्यवादः धन्यवादः। स्वामीजी। धन्यवादः। प्रणाम स्वामी जी। धन्यवादः स्वामी। धन्यवादः स्वामीजी। ओम ओम ओम। अस्तु तर्हि